माँ कूष्मांडा देवी स्तोत्र। ध्यान वन्दे वाञ्छित कामर्थे चन्द्र अर्धकृत शेखरां सिंहरूढाष्टभुजा कुष्माण्डा यशस्वनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारू चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डा यशस्वनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारू चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डा यशस्वनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारु चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्रार्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डाय सस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारु चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्रार्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डाय सस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारु चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कूष्माण्डाय सस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारु चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कूष्माण्डाय सस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारु चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं। स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्र्यादिविनाशिनीं जयन्दाधनदां कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डायशस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारू चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्रादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डायशस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारू चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्रादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितकामर्थे चन्द्र अर्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डायशस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किण रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारू चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्रादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। ध्यान वन्दे वाञ्छितकामर्थे चन्द्रार्धकृतशेखरां सिंहरूढाष्टभुजा कुष्माण्डाय सस्वनिं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाण पदं सुधा कलशचक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीया क्रीदुहगस्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणा रत्नकुण्डलमण्डितां प्रफुल्लवदनां नारु चीकुकां कान्तकपोलां तुङ्गकूचां कोलाङ्गी स्मेरमुखीं क्षीणकटिनिम्ननाभिनितम्बनीं स्तोत्र दुर्गतिनाशिनी त्वमहि दारिद्रादिविनाशिनीं जयन्दाधनदां कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वमहि दुःखशोकनिवारिणां परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्।